एष वै सोमराजायो यजते प्राग्दिशि तिष्ठत्या दधति प्राची दिग्भागे इन्द्रो देवता इन्द्रप्रसादात् राज्याभिवर्धनमश्नुते तेन प्राचीं दिशं जगति तं दक्षिणा परिवहन्ति दक्षिणदिग्भागे धर्मराजो देवता धर्मराजप्रसादात् आगुष्याभिवर्धनमश्नुते तेन दक्षिणां दिशं जयति तं प्रत्यञ्चमावर्तयन्ति प्रतीची दिग्भागे वरुणो देवता वरुणप्रसादात् पुत्रपौत्राभिवर्धनमश्नुते तेन प्रतीचीं दिशं जगति तमुदीति तिष्ठतमुपावहरन्ति उदीची दिग्भागे कुबेरो देवता कुबेरप्रसादात् धनधान्याभिवर्धनमश्नुते तेनोदीचीं दिशं जगति सर्वदिग्भागे ब्राह्मणो देवता ब्राह्मणप्रसादात् सकलसाम्राज्याभिवर्धनमश्नुते तेन सर्वां दिशं जगति सोमेन राज्ञा सर्वा दिशो जगति य एवं वेद तासामेषा परा भवति तस्यैषा परा भवति तस्योत्तरा भूयसे शुभवचनाय वृषशैलाधिप एव दैवतन्नः वृषभाद्रीश्वर एव दैवतं नः फणिशैलाधिप एव दैवतं नः भगवान् वेङ्कट एव दैवतं नः श्रीश्रीनिवासः परदैवतं नः श्रीश्रीनिवासः परमं धनं नः श्रीश्रीनिवासः कुलदैवतं नः श्रीश्रीनिवासः परमागतिर्नः वक्त्राब्जे भाग्यलक्ष्मीः करदरकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदयसरसिजे भूतकारुण्यलक्ष्मीः खट्वाग्रे शौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्तिलक्ष्मीः सर्वाङ्गे सौम्यलक्ष्मीः मयुत्वविजयितां सर्वसाम्राज्यलक्ष्मीः श्रीर्वर्चस्वमागुष्यमारोग्यमाविधाच्छोभामानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं शतसंवत्सरं दीर्घमायुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनां श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।